राम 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 नमः सर्वेभ्यः। येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नो व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वरऋषिं भाष्यकारं पतञ्जलिम् पाणिनिं सूत्रकारञ्च प्रणतोऽस्मि मुनित्रयम्। अद्य आदौ पाठमेव कुर्मः। नूतनः पाठः। पोस्ट has disabled to share। विहान् अस्ति वा? अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये द्वितीयः पादः। धान्यानां भवने एषः प्रथमः पाठः किल। धान्यानां भवने क्षेत्रे खञ् व्रीहिशाल्योः ढक् यवयवक षष्टिकाद्यत् विभाषा तिलमाष उमाभङ्गाणुभ्यः सर्वचर्मणः कृतः खञौ स्क्रीन् दृश्यते वा? आमन्न दृश्यते। यथा मुख सम्मुखस्य चर्मणः खः दर्शनः खः तत्सर्वादेः पथ्यङ्ग कर्मपत्रपात्रम् व्याप्नोति आप्रपदम् प्राप्नोति अनुपद सर्वान्नायानयम् बद्धा भक्षयति ज्ञेयेषु परोवरपरम्पर पुत्रपौत्रमनुभवति अवारपार अत्यन्तानुकामङ्गामी
समां समां विजायते समां समां विजायते समां समां विजायते अत्यश्वीन अद्यश्वीन अद्यश्वीन अवष्टब्धे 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 आगवीनः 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 अनुग्वलङ्गामी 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 अध्वनः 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 यत्खौ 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 अभ्यमित्राच्छ च अभ्यमित्राच्छ च अभ्यमित्राच्छ च गोष्ठात् खञ् गोष्ठात् खञ् गोष्ठात् खञ् भूतपूर्वे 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 अश्वस्यैक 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 अश्वस्य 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 एकाहगमः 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 शालीनकौपीने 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 अधृष्टाकार्ययोः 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 व्रातेन जीवति व्रातेन जीवति व्रातेन जीवति साप्तपदीनं सख्यम् साप्तपदीनं सख्यं साप्तपदीनं सख्यं हैयङ्गवीनं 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 तं ज्ञायां संज्ञायां संज्ञायां तस्य पाकमूले तस्य पाकमूले तस्य पाकमूले पील्बादि पील्वादि पील्वादि कर्णादिभ्यः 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 पुनब्जाहचौ गुणब्जाहचौ गुणब्जाहचौ पक्षात्तिः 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 तेन वित्तः तेन वित्तः तेन वित्तः चुञ्चुप् चणपौ चुञ्चुप् चणपौ चुञ्चुप् चणपौ विनन्द्भ्यां विनञ्भ्यां विनञ्भ्यां नानाञौ नानान्यौ नानान्यौ नसः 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 वेश्शालच् वेश्शालच वेश्शालच शङ्कटचौ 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 सम्प्रोदश्च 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 कटच् कटच कटच अवात्कुटारच्च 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 न ते नासिकायाः न ते नासिकायाः न ते नासिकायाः संज्ञायां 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 टीटङ्नाटच् टीटञ्ஞாटच टीटञ्ஞாटच भ्रटचः भ्रटचः भ्रटचः
नेर्पिडच नेर्बिडच नेर्बिडच बिरीसचौ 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 इनच्पिटच इणच्पिटच इणच्पिटच चिकचिच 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 उपाधिभ्याम् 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 त्यकन्नासन्न त्यकन्नासन् त्यकन्नासन् आ आसन्न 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 त्यकन्नासन्न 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 आरूढयोः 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 कर्मणि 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 घटोठच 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 तदस्य सञ्जातम् तदस्य सञ्जातं तदस्य सञ्जातं तारकादिभ्यः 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 इतच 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 प्रमाणे द्वयसच प्रमाणे द्वयसच प्रमाणे द्वयसच दघ्नं मात्रचः दघ्नन्मात्रचः दघ्नन्मात्रचः पुरुषहस्तिभ्याम् पुरुषहस्तिभ्यां पुरुषहस्तिभ्याम् अञ्च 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 यत् यत्तदेतेभ्यः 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 अत्र दोषः वर्तते। दोषः नाम सन्धिः न कृतः। एवं वक्तव्यं यत्तदेतेभ्यः एवमस्ति। यद् तदेतेभ्यः इति नास्ति, यत्तदेतेभ्यः। यथा मया उक्तं तथा अनुसरन्तु। यत्तदेतेभ्यः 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 परिमाणे वतुप् परिमाणे वतुप् परिमाणे वतुप् किमिदम्भ्याम् किमिदम्भ्यां वोघः ओघः ओघः किमः सङ्ख्या किमः सङ्ख्या किमः सङ्ख्या परिमाणे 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 दति च डति च डति च स्नेहा अस्ति वा? स्नेहा अस्तु, विहान् भवानेव वदतु। सङ्ख्यायाः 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 अवयवेतयप् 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 द्वित्रिभ्याम् द्वित्रिभ्यां द्वित्रिभ्यां तयस्यायज्वा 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 उभादुदात्तः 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 नित्यं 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 तदस्मिन् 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 अधिकमिति अधिकमिति
अधिकमिति दशान्ताड्डः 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 शदन्तविंशतेश्च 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 संख्याया गुणस्य संख्याया गुणस्य निमाने मयट् निमाने मयट् तस्य पूरणे डट् तस्य पूरणे डट् नान्तादसंख्यादेः नान्तादसंख्यादेः मट् मट् थट् च थट् च छन्दसि छन्दसि षट्कति षट्कति कतिपयचतुराम् कतिपयचतुराम् थुक् थुक् बहुपूग बहुपूग गणसङ्घस्य गणसङ्घस्य तिथुक् तिथुक् वतोरिथुक् वतोरिथुक् द्वेस्तीयः द्वेस्तीयः त्रेः सम्प्रसारणं च त्रेः सम्प्रसारणं च विंशत्यादिभ्यः विंशत्यादिभ्यः तमडन्यतरस्याम् तमडन्यतरस्याम् नित्यं शतादि नित्यं शतादि मासार्धमास मासार्धमास संवत्सराच्च संवत्सराच्च षष्ट्यादेः षष्ट्यादेः चासङ्ख्यादेः चासङ्ख्यादेः मतौछः मतौछः सूक्तसाम्नोः सूक्तसाम्नोः अध्याय अनुवाकयोः अनुवाकयोः लुक् विमुक्तादिभ्यः अण् गोषदादिभ्यः उन् तत्र कुशलः पथः आकर्षादिभ्यः कन्
कन कन धनहिरण्यात् ध धनहिरण्यात् धनहिरण्यात् कामे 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 स्वाङ्गेभ्यः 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 प्रसिते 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 उदरात् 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 ठगाद्यूने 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 सस्येन परिजातः सत्येन परिजातः सस्येन सत्येन सस्येन सत्येन नास्ति सस्येन परिजातः सस्येन परिजातः अंशंहारी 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 तन्त्रात् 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 अचिर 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 अपहृते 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 ब्राह्मणकोष्णिके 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 संज्ञायाम् संज्ञायां संज्ञायां शीतोष्णाभ्याम् शीतोष्णाभ्यां शीतोष्णाभ्यां कारिणि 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 अधिकम् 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 अनुकाभिक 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 अभीकः कमिता अभीकः कमिता अभीकः कमिता पार्श्वेन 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 अन्विच्छति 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 अयशूल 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 दण्डाजिनाभ्याम् दण्डाजिनाभ्यां दण्डाजिनाभ्यां ठक्ठञौ ठक् ठञौ ठक् ठञौ तावतिथं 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 ग्रहणमिति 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 लुग्वा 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 स एषाम् स एषां ग्रामणीः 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 शृङ्खलमस्य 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 बन्धनं करभे बन्धनं करभे बन्धनं करभे उत्क उन्मनाः उत्क उन्मनाः उत्क उन्मनाः कालप्रयोजनात् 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 रोगे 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 तदस्मिन्नन्नं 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 क्षम्यतां तेनालम् इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे पञ्चमाध्याये पञ्चमाध्याये पञ्चमाध्याये
प्रथमे पादे द्वितीये पादे द्वितीये पादे द्वितीये पादे प्रथमो भागः प्रथमो भागः प्रथमो भागः अस्तु सम्योक्तं धन्यवादाः Now I will call out the names, then we will go to the practice session. सर्वेपि सचित्रं दर्शयन्तु इति प्रार्थये। सत्यमूर्ति महोदय। नमस्ते महोदय। नमस्ते। नमस्ते। अनसूया भगिनी, अनुराधा सिंगी। Namaskar Acharya. I can't show my picture. I am not well. I hurt myself. Astu. So for few days I can't show. Dhanyawada. धन्यवादः। लावण्या भगिनी, बालसुब्रह्मण्यम एमपी, भरणीश्वरी, भाग्यलक्ष्मी एम। Namaste Acharya. नमस्ते। भारती जी, भारती जी नमस्ते। भाविनी किमानी, विश्वजित, चित्रा श्रीकांत। नमस्कार महोदय। नमस्कारः। देवव्रत, राम राम महोदय। राम राम। सौम्य प्रशांत, हरि ओम महोदय। हरि ओम। आने मेरी गीता कृष्णमूर्ति भगिनी, गीता कृष्णमूर्ति भगिनी नास्ति वा? गिल्स महोदय। हरि ओम नमस्ते। हरिलक्ष्मी, जवाहर कन्नन, कृष्णा मंडल, लक्ष्मी राम सुब्रमण्यन। हरि ओम महोदय। हरि ओम नमस्ते। ललिता नरसिंहन, ललिता नरसिंहन, लंका सूर्यकांतम, लंका सूर्यकांतम भगिनी। नमस्ते महोदय। नमस्ते। एमएल गुप्ता, मानस दे, मुत्तलक्ष्मी भगिनी। राम राम आचार्य। राम राम राम। नलिनी संपत भगिनी, नलिनी भगिनी, भाविनी भगिनी। अस्तु। नलिनी संपत् नास्ति वा? नलिनी भगिनी नास्ति। अस्तु। नरसिंहन, पूंगोडी हरिहरन, प्रगति हेगड़े। नमस्ते महोदय। नमस्ते। प्रत्यभिज्ञा, त्रिपुर सुंदरी भगिनी। हरि ओम महोदय। अस्मि। हरि ओम। रामकृष्ण शास्त्री महोदय। नमस्कारः। नमस्कारः। एस वेंकटरामन। नमस्ते महोदय। महोदय एकं क्षणम्। एस वेंकटरामन, अन्यः वेंकटरामन इति अस्ति वा? वेंकटरामन शिवसुब्रमण्यन एकः अस्ति। Other than these two, is there any other Venkataraman? वेंकट शिवसुब्रमण्यन अहं जानामि। अन्यः कोऽपि अस्ति वा वेंकटरामन? Name is repeated thrice. अखिला भगिनी, सागर हेगड़े, अखिला भगिनी। नमस्ते महोदय। सागर महोदय नमस्ते। अखिला भगिनी नास्ति वा? संपूर्णं भगिनी। आम भगिनी। आम महोदय। राम राम। राम राम। नमस्कार। संदाल पद्मावती भगिनी। Ram Ram Mहोदय. राम राम। शारदा पालवलस,
शारदा भगिनी, शारदा पाल्वत्सला अस्ति वा? शारदा गोपालन् भगिनी, अस्मि महोदय। नमस्ते। सारजा भगिनी, नमस्ते महोदय। अस्ति किल। शान्तिराजगोपालन् भगिनी, नमस्ते महोदय। नमस्कार। अस्तु। शारदा देवी, शारदा देवी अस्ति। शीतल शाह, श्यामला राजीव, नमस्ते महोदय। नमस्ते। नमस्ते। श्याम सुब्रमण्यन, शैलजा वेंकटरामन, स्नेहा, सोनिया भगिनी, सौम्या CS, राम राम महोदय। सोनिया भगिनी नास्ति वा? सोनिया भगिनी अद्य नास्ति। श्रीकृति नारायण, राम राम। श्रीरंजनी मोहन रामन, श्रीरंजनी मोहन रामन अस्ति वा? श्रीविद्या, राम राम राम। राम राम राम। सुब्बलक्ष्मी, सुब्बलक्ष्मी, सुब्बराव महोदय, नमस्कार। राम राम राम। नमस्ते। नमस्कार। राम नमस्कारः। सुचित्रा भगिनी, सुचित्रा भगिनी, राम राम राम। राम राम। सुजाता भगिनी, सुजाता भगिनी, सुशीला सुब्रमण्यन भगिनी, नमस्कार। स्वस्ति देवर्षि भगिनी, जी नमस्ते। नमस्ते। उमा अवधानी भगिनी, राम राम। राम राम राम। नमस्ते। वनजा नमस्ते। भगिनी, नमस्कार महोदय। नमस्कार। वेंकटरामन शिवसुब्रमण्यन, रामाचार्य राम राम। राम राम। नमस्ते। वेंकटरामन यस और जस्ट वेंकटरामन। नमस्ते विहान, wait, yes Venkataraman you already told, right? आम महोदय। इदानीम् अन्यः, the third Venkataraman Mahodaya. Wait, Venkataraman Mahodaya, can you open your video? Yes, Venkataraman Mahodaya. क्षम्यतां महोदय, अहं बहिः अस्मि। एवं वा, अस्तु। अस्तु। विहान जीवी अय्यर महोदय, नमस्ते महोदय। नमस्ते। हेमा यलवर्ति भगिनी, सर्वेषां नामानि उक्तानि इति मन्ये। नमस्ते महोदय। नमस्ते। अखिला भगिनी नमस्ते। हेमा भगिनी नमस्ते। We will continue with the practice. महोदय मम ध्वनि श्रूयते किल? आमाम्, इदानीं श्रूयते श्रीरञ्जनी भगिनी। अस्तु। Okay, we will practice now. Those who would like to chant, I think last class I didn't give chance to 3 people, Sri Vidya and 2 others. I think I will start with you 3. Sri Vidya, वदति वा? राम राम राम। राम राम राम। कण्ठस्थीकृतं वा? I could do up till 80. Okay. Will you chant that? Okay. Okay. प्राक्रीताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषः विरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् वृषभो
ऋषभोपानहोर्यः चर्मणो Again. ऋषभोपानहोर्यः चर्मणो Panahornyah. That nga is not heard. पानहोर्न्यः चर्मणोऽन्य तदस्य तदस्मिन् स्यादिति Nispadibhyah. असमासे निष्कादिभ्यः शताच्च खन्यतावशते संख्याया अतिशदन्तायाः कन् ततो अण् is it अण् Yes. Sahasradan. द्वित्रिपूर्वादञ्च तेन क्रीतम् Okay, that is another an. Sahasradan. Vimshatika sahasradan. Sahasra vasanadan. Kshamata. शतमानविंशतिकसहस्रवसनादन् अध्यर्धपूर्वद्विगोर्लुगसंज्ञायां विभाषाकार्षापणसहस्राभ्याम् तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्यजो संख्यापरिमाणाश्वादेर्यत् पुत्राच्छ च सर्वभूमिपृथिवीभ्यां तत्र च दीयते नियुक्तम् ततः प्राक् दीयते. ओके तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धाट्ठन् भागाद्यच्च धरति वहति भाराद्वंशादिभ्यः वस्नाद्रव्याभ्याण्ठन् कनौ भृतयः. What was the word? भृतयः. भृतयः. सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्याया संज्ञा संघसूत्राद्ययनेषु पुत्राच्छ च सर्वभूमिपृथिवीभ्यामणयो कडङ्कर. कर्मवेशाद् यत् क्षम्यताम्. I was on mute. श्यामला भगिनी धन्यवादाः. भरणीश्वरी भगिनी. नमस्ते महोदय। धन्यवादाः महोदय। नमस्ते महोदय। नमस्ते। तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मण्युहं समयस्तदस्य प्राप्तं ऋतोरन् छन्दसि कालाद्यत् प्रकृष्टे ढञ् प्रयोजनं विशाखाषाढादन मन्तदण्डयोः अनुप्रवचनादिभ्यश्च समापनात् सपूर्वपदात् ऐकाघरीकच्छौरे आकालिकढात्यन्तवचने तेन तुल्यं क्रियाच्चेत्वतिः तत्र तस्यैव तदर्हम् उपसर्गाच्छन्दसि धात्तवर्ते तस्य भाववतलौ आचत्वात् न नैपूर्वात् पुरुषात् चतुरसङ्गत लवणवटयुधकथरसलसेभ्यः पृत्वादिभ्य इमानि ज्वा वर्णधृडादिभ्यः श्ययञ्च गुणवचरब्रह्माणादिभ्यः कर्मणि च तेनाद्यन्नलोपश्च संख्युर्यः कपिज्ञात्योर्ढक् पत्यन्तपुरोहितादिभ्यो यक् प्राणभृज्जाधिवयो वचनोद्घान्त्रादिभ्योऽङ् हायनान्तयुवादिभ्योन् इघन्ताच्च लहुपूर्वात्
योपधाद् गुरुपोत्तमाद् उयि द्वन्द्वमनोज्ञादिभ्यश्च भगिनी गोत्रचर श्रूयते वा? श्रूयते वा? 130 अस्तु, अनवर्तयतु। गोत्रचरणाश्लाघात्याकारधत वेदेषु होत्राभ्यश्च ब्राह्मणस्त्वः प्राकृता ब्रह्मणस्त्वः ब्रह्मणस्त्वः प्राकृताच्चताश्च सर्वभूमि सप्तनोमासात् तस्मै प्रभवति ननं पूर्वात् षोडश इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः। धन्यवादः। सम्यक्, धन्यवादाः। सौम्या रामन् भगिनी। नमस्ते महोदय। Just a minute. Okay, three are there. We'll try to finish. Soumya Raman Bhagini. From start 81. 81. मासाद्वयसि यत् कचां that from there no. Yes. द्विगोर्यप षण्मासान् यच्च अवयसि तंश्च समायाः कः द्विगोर्वा रात्र्यः संवत्सराच वर्षालुक्ष चित्तवती नित्यं षष्टिकाः षष्टिरात्रेण पच्यन्ते वत्सरान्ता छन्दसि सम्परिपूर्वात् खच तेन परिजय्य लभ्यकार्यसुकरं तदस्य ब्रह्मचर्यं ब्रह्मचर्यं तस्य च दक्षिणा यज्ञाकेभ्यः तत्र च दीयते कार्यं भववत् व्युष्टादिभ्यो तेन यथा कथा च हस्ताभ्यां न्यतौ सम्पादिनी। महोदय किञ्चित् उपरि कर्मवेशाद्यत् तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मण उकै। अलम भगिनी। धन्यवादः। वनजा भगिनी। नमस्कारः महोदय। नमस्ते। 101. तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मण उकनै समयस्तदस्य प्राप्तं ऋतोरन् छन्दसिखस् कालाद्यत्। किञ्चिदुपरि महोदय। प्रकृष्टे ठञ् प्रयोजनं विशाखाषाढादन्मन्थदण्डयोः अनुप्रवचनादिभ्यश्चः समापनात् सपूर्वपदात् ऐकागारिकचौरे आकालिकडाद्यन्तवचने तेन तुल्यं क्रिया चेद्वतिः तत्र तस्यैव तदहम् अपसर्गच्छन्दसि उपसर्गच्छन्दसि धात्वर्थे तस्य भावस्वतलौ आच्यत्वात् ननै पूर्वात् तत्पुरुषात् चतुरसंगत लवणवटयुत कतर रसलेभ्यः पृथ्वादिभ्य इमनिज्वा। धन्यवादाः भगिनी, धन्यवादाः।
Satyamurthy Mahodaya, last person for today. नमस्ते महोदय कुतः आरम्भं करोति 122. 122 कृत्वादिप्य इमानि निज्वा इमनिज्वा क्षम्यतां कृत्वादिप्य इमनिज्वा वर्णदृढदिव्यः दिव्यः न्यायञ्च गुणवचन ब्राह्मणादिभ्यः कर्मणि च स्वतेनान्यनालोपस्य सख्युर्यः कभिज्ञायोर्टक् पत्यन्त पुरोहितादिभ्यो यक् प्राणप्रज्ञादि वचनात् गात्रादिभ्योञ्च वचनात् गात्रादिभ्योञ् अयनान्त युवादिभ्योन् इहन्ताञ्च लघुपूर्वात् योपादात् गुरुपोत्तमात् वृञ्ज द्वन्द्वमनोज्ञादिप्येच्छ गोत्रचरणाञ्चला गारता वेदेषु होत्राण्यच्च ब्रह्मणस्त्वः प्राकृताच्च सर्वभूमि सप्तान्य किञ्चित् उपरि गच्छतु महोदय अहं न दृष्टवान् तत्र प्रकृताञ्चातात् सर्वभूमि सप्तान्यो मासात् तस्मै प्रभवति ननञ् पूर्वात् षोडश इति पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः धन्यवादः Namaste. 91st Sutra. When we say Vatsara, the Takara, we have to make it Mahaprana, is it? In Vedic chanting, we do that. So those who have practiced that, they will get it. So usually when I tell, it will come as Samvatsara, that Mahaprana comes. But in colloquial or in a Laukika chanting, that is not there. Oh. No. Dhanyavad. Mahodaya, namaskara. Namaste. Sir, next week we are having the Samargosa Parayanam exam from 25th to 27th. I have opted for 27th, 5 o'clock, sir. Okay. So, can I come late for this class? After okay. After completion. And the second point, G. Bharati Mahodaya ek asti, apna group mein. She has Kantasthikaranam, Pradhamadhyaya, Kantasthikaranam kiya sir, Ashtajyayi. She wants to give her exam. What she has to do? She can give the exam when this time the chapter end exam is there, right? The fifth chapter end. At that time, she can give those chapters also. Okay, sir. So this we have been telling. If you want to give the previous chapters also, you can give when we have the chapter end assessment. During chapter end assessments, it is not only about this chapter. You can give the previous chapters also.
From Okay, sir. first chapter to fourth chapter or seventh, eighth chapter, if you want to give, you can give. Okay, thank you, sir. धन्यवाद. धन्यवादः महोदय अहमेव भारत महोदय धन्यवाद. धन्यवादः महोदय धन्यवादः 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 महोदय धन्यवादः महोदय धन्यवादः Shamala Bhagini, did you have a question? Yes, Mahodaya. On Ah. 26th, I have to appear for that exam. Okay, Amar you Kusha. can appear. You can appear. So I can't attend this class. Okay, that's okay. Thank you. Dhanyavada.